ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्दिशीयप्रकरणे भवामः। प्राग्दिशीयप्रकरणस्य अस्माकं क्रमे तत्र तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीयपाठे सर्वादौ वयं तत्र पठितवन्तः सूत्रम् एतदस्त्रतसौ जानुवात्तौ इति। तस्य अर्थः दृष्टः। अन्वादेशविषये एतदः अश् स्यात् स च अनुदात्तः त्रतसोः परतः भवति। तौ च अनुदात्तौ स्तः। नाम तौ त्रतसौ अपि अनुदात्तौ भवतः। तत्र सामान्यादेशपरकं वचनम् उदाहरणे एतस्मिन् ग्रामे सुखं वसामः इति पठितं। किञ्च तत्र अन्वादेशपरकं वचनद्वयं तत्र पठितम्। अतोऽत्राधीमहे अतो न गन्ताः स्मः इति वचनद्वयं च तत्र पठितम्। तदनन्तरं तत्र नाम प्रकृते अश् इति आदेशः अस्माभिः दृष्टः एतत् शब्दस्य स्थाने। अतः इत्यत्रापि अत्र इत्यत्रापि अन्वादेशविषयः वर्तते। अनुदात्तार्थं चेदं वचनं कृतं भवति इति तत्र अस्माभिः व्याख्यादिषु दृष्टम्। अग्रे इतराभ्यो विदृश्यन्ते इति सूत्रं पठितं। पञ्चमी सप्तमीतरविभक्त्यन्तादपि तसिलादयः दृश्यन्ते इति तस्य अर्थः दृष्टः। ततः तत्र वार्तिकमपि दृष्टं। दृशिग्रहणात् भवदादियोगे एव इति। सः भवान् ततो भवान् तत्र भवान् तं भवन्तं ततो भवन्तं तत्र भवन्तम् एवं खलु। सः दीर्घायुः ततः दीर्घायुः तत्र दीर्घायुः। सः देवानां प्रियः ततः देवानां प्रियः तत्र देवानां प्रियः। सः आयुष्मान् ततः आयुष्मान् तत्र आयुष्मान् इत्यादीनि रूपाणि अस्माभिः प्रत्ययान्तानि तल् प्रत्ययान्तानि च साधितानि। समीचीनं। ततः अग्रे सूत्रम् अस्माभिः पठितं। सर्वैकान्यकिन्यततः कालेदा सप्तम्यन्तेभ्यः कालार्थेभ्यः स्वार्थे दा प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। सर्वस्मिन् काले सदा अथवा सर्वदा इति रूपद्वयं भवति। तत्र सर्वस्य सौन्यदर्शयान्ति इत्यनेन सर्व इत्यस्य स्थाने स इति आदेशः अपि अस्माभिः कृतः। यद्विधायकं सूत्रं च अस्माभिः पूर्वं पठितं। ततः एकदा अन्यदा कदा यदा तदा इत्यादीनि अन्यानि अपि रूपाणि साधितानि। प्रत्युदाहरणं तु काले किं सर्वत्र देशे इति पठितं। ततः इदमो र्हिल् इति सूत्रं पठितं। सप्तम्यन्तात् काले इदम् इत्यस्मात् शब्दात् सप्तम्यन्तात् र्हिल् इति प्रत्ययः भवति। तस्य अर्थः दृष्टः। हस्यापवादः इति तत्र उक्तं मूले एव उदाहरणं साधितम् एतर्हि तस्य च अर्थः अस्मिन् काले इति अस्माभिः दृष्टः। प्रत्युदाहरणं तत्र इह देशे इति पठितं। नाम तत्र कालार्थो नास्ति अतः कृत्वा र्हिल् प्रत्ययोऽपि न भवति इति भावः। ततः परम् अधुना इति शब्दः अधुना इति सूत्रम् अस्माभिः पठितम्। इदमः सप्तम्यन्तात् कालवाचिनः स्वार्थे अधुना प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। इदम् इत्यस्य स्थाने इष् भवति। यस्य च इत्यनेन तस्य इशः अवशिष्टस्य इ इत्यस्य नाम षित् अस्ति सः शकारस्य इति संज्ञा भवति। अनुबन्धलोपानन्तरम् इ इति अवशिष्यते। तस्यापि यस्य च इत्यनेन लोपः भवति। अधुना इति प्रत्ययमात्रम् अवशिष्यते। अधुना इत्येव च प्रयोगः तत्र भवति। तत्र
वैयाकरणीम् औपनिषदीं च प्रक्रियामाश्रित्य कश्चन श्लोकः अपि रुचिकरः व्याख्यात्रा उक्तः। उदितवति परस्मिन् प्रत्यये शास्त्रयोनो गतवति विलयं च प्राकृते प्रपञ्चे सपदि पदमुदीतं केवलः प्रत्ययो यत् तदीयदिति मिमीते कोऽधुना पण्डितोऽपि इति अन्योपि श्लोकः तत्र अस्माभिः नाम कश्चन श्लोकः तत्र अर्थद्वयोपेतः पठितः व्याख्यायां। तदनन्तरं दानीं च इति सूत्रं पठितं। तत्र इदम् इत्यस्मात् शब्दात् दानीम् इति प्रत्ययः भवति। इदम् इत्यस्य स्थाने इशादेशः भवति। इदानीम् इति रूपं सिद्धं भवति। तदनन्तरं तदोदा च इति सूत्रं पठितं। तत्र तदा तदानीम् इति रूपद्वयं पठितं। तत्रैव एकं वार्तिकमपि पठितं। तदोदावचनमनर्थकं विहितत्वात् नाम ततः दा प्रत्ययस्य वचनं न कर्तव्यं यतः सर्वैकान्यकिन्य ततः काले दा इत्यनेन एव तत्र सिद्धिर्भवति अतः। तदनन्तरं तत्र अनद्यतने हृदन्यतरस्याम् इति सूत्रम् अग्रिमम् अस्माभिः पठितं। कर्हि कदा यर्हि यदा तर्हि तदा इत्यादीनि उदाहरणानि तत्र साधितानि। एतस्मिन् काले एतर्हि इति च अपि रूपं तत्र साधितं। तदनन्तरं तत्र अग्रिमसूत्रे 14 शब्दानां निपातनं कृतं। तत्सूत्रम् अस्माभिः पठितं पठ्यमानं च वर्तते। सद्यः परुत्परार्यैर्शमः परेद्यव्यद्यपूर्वेद्युरन्येद्युरन्यतरेद्युरितरेद्युरपरेद्युरधरेद्युरुभयेद्युरुत्तरेद्युः इति। अस्मिन् सूत्रे अस्माभिः तत्र प्रथमस्य शब्दस्य चिन्तनं कृतं। सद्यः इति यत् प्रथमं पदं वर्तते नाम सद्यः इत्यत्र किं किं निपात्यते इति तत्र मूले एव उक्तं। समानस्य स्वभावोऽद्यश्चाहनि इति। समाने अहनि इत्यस्मिन् अर्थे सद्यः इति निपात्यते। तत्र समान इति शब्दस्य स्थाने स इति आदेशः क्रियते। अपि च द्यस् इति प्रत्ययः च निपात्यते। निपातनवशादेव इदं सर्वमपि भवति इति अस्माभिः तत्र पठितं। व्याख्यात्रा चापि अत्र उक्तम्। अपि च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थमासन्। समानस्य स्वभावोऽद्यश्चाहनीति भाष्यवाक्यमिदम् अहर्वृत्तेः समानशब्दात् सप्तम्यन्तात् द्यस् प्रत्ययः समानस्य स्वभावश्च निपात्यते इत्यर्थः। सद्यः समाने अहनि इत्यर्थः इति च तत्र अस्माभिः पठितम्। एतावान् विषयः अस्माभिः पठितः। इदं सूत्रं नाम अस्य सूत्रस्य सद्यः परुत्परार्यैर्शमः इत्यादि सूत्रस्य एकमेव शब्दमादाय एतावता अस्माभिः विमर्शः कृतः वर्तते। अन्यः अवशिष्टः भागः अस्य सूत्रस्य अस्माभिः तत्र पठनीयः वर्तते। एवञ्च अस्माकं क्रमे तद्धितेषु प्राग्दिशीयप्रकरणस्यास्य अयं तृतीयः पाठः तत्र प्रवृत्तः। अधुना तावत् तद्धितेषु प्राग्दिशीयप्रकरणस्यास्य अस्माकीने क्रमे तत्र चतुर्थः पाठः अग्रिमः पाठः आरब्धः भवति। व्याख्यातारम् अनुसरामः। किं कथयति? पूर्वपूर्वतरयोः परादेश उदारि च संवत्सरे मूले इदं वाक्यम् उक्तमस्ति। मूलमपि पश्यामः। पश्यन्तु किमुक्तं? पूर्वपूर्वतरयोः परादेश उदारि च प्रत्ययौ संवत्सरे नाम भाष्यवार्तिकमिदं भाष्यस्य वचनमिदं भवति। भाष्यकारेण अस्माकं कृते इदं बोधितं यत् अत्र अग्रे विद्यमानयोः शब्दयोः किं किं निपात्यमानं वर्तते। अग्रे शब्दद्वयं वर्तते। किं? परुत् परारि एतद् अव्ययद्वयं वर्तते। सम्यक् आगच्छन्तु व्याख्यानं प्रति। किं कथयति इत्यपि भाष्यवाक्यम् अग्रे कथयति। उच्च आरिश्च इति द्वन्द्वः। उच्च आरिश्च सत्यम् उच्च आरिश्च इति द्वन्द्वः भवति।
नाम पदच्छेदः द्रष्टव्यः। पूर्वतरयोः इति षष्ठीद्विवचनं वर्तते। पूर्वञ्च पूर्वतरञ्च पूर्वतरेतयोः पूर्वतरयोः परादेशः परश्चासौ आदेशश्च परादेशः पर इति आदेशः। उदारी च संवत्सरे उदारी इति अस्ति खलु। उदारी इत्यस्य विग्रहं कथयन् अस्ति व्याख्याता। किं कथयति? उच्च आरी आरिश्च इति द्वन्द्वः। नाम तत्र विषयद्वयम् अस्ति। उद् इति एकः वर्तते, आरी इति च अपरः वर्तते। उदारी च प्रत्ययौ, नाम एतौ प्रत्ययौ स्तः, संवत्सरार्थे एतौ विधीयेते इति सम्यक् कथयति। नाम अस्य भाष्यवाक्यस्य अर्थं कथयति। नाम भाष्यवार्तिकस्य अर्थं कथयति व्याख्याता। कथयति सप्तम्यन्तात् इमौ प्रत्ययौ संवत्सरे अभिधेये। सप्तम्यन्तात् प्रातिपदिकात् एतौ प्रत्ययौ, कौ प्रत्ययौ? उद् इति प्रत्ययः, आरिः इति च प्रत्ययः संवत्सरे अभिधेये विधीयेते। सम्यक्। तर्हि कस्मात् विधीयते? नाम पूर्व इति शब्दात् क्रमशः यथासङ्ख्यम् उत् इति प्रत्ययः भवति। सः तित् प्रत्ययः, तस्य उ इति अवशिष्यते। सम्यक्। पूर्व उत् इति स्थितिः जायते। पूर्व उत् इत्यवस्थायां पूर्वशब्दस्य परादेशः अपि एतेन अत्र निपात्यते। सम्यक्। पूर्वशब्दस्य परादेशः निपातितश्चेत् का स्थितिः जाता? पर उत्, पर उ। यस्य चैतन्येन पर इत्यत्र रेफोत्रवर्ती यः अकारः वर्तते तस्य लोपः भवति। पर उ परु इति तत्र नैव उत् तित् नास्ति, क्षन्तव्यः। उत् तित् नास्ति, सः अतिदेव अस्ति। नाम अनुबन्धः नास्ति, इति संज्ञकः नास्ति। यतः उदाहरणं किं साधनीयम्? उदाहरणं परुत् इति साधनीयं वर्तते। तकारान्तम् उदाहरणम् अत्र अस्माभिः साधनीयं वर्तते। अतः पर उत् यस्येति च पर उत् परुत् इति रूपं तत्र सिद्धं भवति। एवं खलु। ततः पूर्वोत्तरशब्दात् कः प्रत्ययः? आरी शब्द, आरी प्रत्ययः। तर्हि पूर्वोत्तर आरी। पूर्वोत्तरशब्दस्य स्थाने एतेन अत्रैव सूत्रे एव पर इति आदेशः च निपात्यते। नाम भाष्यवार्तिकं यद् वर्तते व्याख्यानपरकं तेन इत्थं ज्ञायते। तर्हि पूर्वोत्तरशब्दस्य स्थाने पर इति आदेशः जातः। का स्थितिः जाता? पर आरी। एवं खलु। यस्य चैतन्येन रेफोत्रवर्तिनः आकारस्य लोपः कृतः चेत् परारी इति रूपं सिद्धं भवति। सम्यक्। नाम गतवर्षं यद् वर्तते तस्य कथनाय परुत् इति उच्यते। विगतवर्षं यद् वर्तते तस्य कथनाय परारी इत्युच्यते। इति अव्ययं वर्तते। एतद्द्वयमपि अव्ययं भवति। मया मम मातृभाषा स्मर्यते। तत्र हिमाचलेषु पहाडी भाषायां परुत् इति, नाम तत्र तकारः नास्ति, तकारभिन्नतया उच्यते परु इति। पश्यन्तु कियत् सामीप्यं संस्कृतेन वर्तते। एतेन ज्ञायते यत् संस्कृतेन एव अन्याः भाषाः सर्वाः अपि उत्पन्नाः अथवा अपभ्रंशत्वेन आगताः। परु इति उच्यते। तत्र शुद्धपहाडी शब्दः परु इति, परन्तु संस्कृते परुत् अस्ति। ईषदेव भेदः। परारी इत्यस्य कृते तत्र वदन्ति परार्, रेफान्ततया प्रयुज्यते परार्, परन्तु कियत् सामीप्यम् अस्ति पश्यन्तु। परुपरार् इति वदन्ति। समीचीनम्। अतः नितान्तमेव अस्माकं मातृभाषाः अथवा प्रान्तीयाः भाषाः याः वर्तन्ते तासु अपि महत्तत्त्वं संस्कृतस्य वर्तते, अथवा संस्कृतस्य महती काचित् छाया तेषु तासु भाषासु विद्यते। संस्कृतस्य महान्तः बहवः शब्दाः अस्माकं प्रान्तीयभाषासु भवन्ति। अस्तु, तर्हि
तदेव पूर्वस्मिन् वत्सरे परुत् नाम सिद्धम् उदाहरणं यद् वर्तते तस्य अर्थसहितं कथनं कुर्वन्नस्ति मूले। पूर्वस्मिन् संवत्सरे परुत् पूर्वतरे संवत्सरे परारीः इत्युच्यते। सम्यक्। अग्रिमः शब्दः वर्तते तत्र सूत्रे, नाम अग्रिमं पदं वर्तते ऐषमः। ऐषमः इत्यस्य सिद्धिः कथं भवेत्, अत्र किं किं निपातितम् अस्ति तद् कथयति मूलकारः। पश्यन्तु, इदमः इष् समसण् इति कथयति। कोऽपि प्रायः तत्र व्याख्यातारं पश्यामः, किं कथयति पश्यन्तु। इदमः इष्, इदमः इत्यस्य स्थाने इष् इति निपात्यते। समसण इत्यपि भाष्यवाक्यं, नाम इदमः इष् समसण इति भाष्यस्य वाक्यं वर्तते इति। नाम इदम् इत्यस्मात् शब्दात् समसण इति प्रत्ययः भवति, समस् इति तस्य अवशिष्यते। तदेव व्याख्याता कथयति समसणि णकारः इत्। नाम समसण इति यः प्रत्ययः वर्तते तस्मिन् प्रत्यये यः णकारः वर्तते सः णकारः इत् संज्ञकः वर्तते। सकारादकारः उच्चारणार्थः। तत्र सकारात् परतः यः अकारः वर्तते सः तु उच्चारणं, नाम समस् इति अवशिष्यते। का स्थितिः जायते, मूलतः तत्र इदं समस् इति स्थितिः जायते। इदमः स्थाने इष् इति आदेशः अपि अत्रैव निपात्यते। इशः इ अवशिष्यते, इ समस् कथयति व्याख्याता। णित्वात् आदिवृद्धिः, नाम समसण इति णित् वर्तते, अतः तत्र तद्धितेषु जामादेः इत्यनेन आदिवृद्धिः भवति। ऐ समस्, समीचीनम्। ऐ समस्, तदनन्तरं षत्वं भवति आदेशप्रत्यययोः। ऐषमस् सुप्रत्ययः, अव्ययादाप्सुपः इत्यनेन सोर्लोपः। ऐषमस् सस्य ऋत्वविसर्गे सति ऐषमः इति रूपं तत्र सिद्धं भवति। कस्मिन् अर्थे इदं रूपं प्रयुज्यते इति चेत् मूले पश्यन्तु, अस्मिन् संवत्सरे ऐषमः इति। अस्मिन् संवत्सरस्य अर्थे, नाम वर्तमाने यः संवत्सरः प्रचलति तत्संवत्सरार्थे ऐषमः इति अव्ययं प्रयुज्यते इति भावः। समीचीनं। मूले किमस्ति अग्रे पश्यन्तु, परस्मादेद्यव्यहनि। यतः सूत्रे ऐषमः एतदनन्तरं यः शब्दः वर्तते सः भवति परेद्यवि। कः शब्दः, परेद्यवि। अतः परेद्यवि इत्यस्य रूपसिद्धिविषये अधुना उच्यमानं वर्तते। परेद्यवि इति अव्यये किं किं निपात्यते तत् कथ्यमानं वर्तते। किमुच्यते, परे परस्मात् परस्मादेद्यव्यहनि, परेद्यविति रूपं साधनीयं वर्तते। व्याख्याता कथयति परस्मादेद्यव्यहनि इत्यपि भाष्यवाक्यं कथयति। सप्तम्यन्तात् एद्यविः इकारान्तः प्रत्ययः स्यात्। वार्तिकस्य पदं कथं पदच्छेदः, परस्मात् एद्यवि अहनि। अहन्यर्थे नाम दिनार्थे तत्र एद्यवि इति प्रत्ययः भवति। कस्मात्, परस्मात्। तदेव कथयति व्याख्याता। सप्तम्यन्तात् एद्यविः इकारान्तः प्रत्ययः, नाम एद्यविधि इकारान्तः प्रत्ययः तत्र विधीयते इति भावः। एवं खलु। तर्हि परस्मिन् अहनिति विग्रहः तु क्रियते एव। पर इति सप्तम्यन्तात् एद्यवि इति प्रत्ययः भवति। पर एद्यवि इत्यवस्थायां यस्य चैत्यनेन रेफोत्रवर्तिनः अकारस्य लोपः भवति। पर एद्यवि, परेद्यवि इति रूपं तत्र सिद्धं भवति। नाम अग्रिमं यद्दिनं भवति, एकं तु अद्यतनदिनं यद् वर्तमाने प्रचलत् वर्तते, ततः अग्रिमं यद्दिनं भवति तद्दिनं परेद्यवि इत्युच्यते। एवं खलु।
अतः इदमपि एकम् अव्ययं भवति। तदेव मूले उक्तं परस्मिन् हनि परेत्यवि इति। ततः अग्रे वर्तते मूले पश्यन्तु इदमोष्भावोद्यश्च यतः अग्रे अस्माभिः उदाहरणं साधनीयं वर्तते। तत्र परेद्यवि एतदनन्तरं सूत्रे भवति अद्य। सद्यः इति तु पूर्वं साधितम्, अद्य इति साधनीयं वर्तते। तर्हि अद्य इति कथं सिद्ध्यति तद्विषये अस्ति उच्यमानं। तदर्थं मूले सूत्रमुक्तमेव इदमोष्भावोद्यश्च। व्याख्याता कथयति इदमोष्भावोद्यश्च इत्यपि भाष्यवाक्यं, नाम इदं वाक्यमपि भाष्ये पठ्यते। कथयति सप्तम्यन्तात् अकारान्तः द्यप्रत्ययः, इदं शब्दात् द्यप्रत्ययः भवति। इदम् इत्यस्य स्थाने अश् इति आदेशः च निपात्यते। अतः अद्य अद्य सुप्रत्ययः व्ययादाप्सुपः इत्यनेन तस्य लोपः भवति। अतः अद्य इति रूपं तत्र सिद्धं भवति। समीचीनं। तदनन्तरम् अग्रिमं शब्दं वयं पश्यामः चेत् पूर्वेद्युः, अथवा अग्रिमं यत् पदं वर्तते, यत् साधनीयम् अस्ति अस्माभिः, अद्य एतदनन्तरं यत् पदं वर्तते तत् पदं वर्तते पूर्वेद्युः। तत्र पूर्वेद्युः, अन्येद्युः, उभयेद्युः, एतेषां शब्दानां विषये क्रमशः व्यवस्था उच्यमाना वर्तते। व्याख्याता कथयति पूर्वान्यन्यतरेतरापराधरो भयेत्तरेभ्यः एद्युश्च इत्यपि भाष्यवाक्यं, नाम भाष्ये इदं वाक्यम् उक्तं वर्तते इति। कोऽर्थः? अर्थात् तदेव तत्र दिनार्थे गम्यमाने पूर्व, अन्य, अन्यतर, इतर, अपर, अधर, उभय, उत्तर इति एभ्यः शब्देभ्यः एद्युस् इति प्रत्ययः निपात्यते। सम्यक्। अतः पश्यन्तु, अत्र पूर्व इत्यस्मात् उत्तर इति शब्दं यावत्, नाम मूले तत्र पूर्वेद्युः, अन्येद्युः, अन्यतरेद्युः, इतरेद्युः, अपरेद्युः, अधरेद्युः, उभयेद्युः, उत्तरेद्युः, नाम आन्तं यावत् सर्वेषामपि शब्दानां व्यवस्था एतेन भाष्य वार्तिकेन उच्यते, यत् कस्मिन् कस्मिन् शब्दे किं किं निपात्यते इति भावः। तर्हि पूर्व, अन्य, अन्यतर, इतर, अपर, अधर, उभय, उत्तर अष्टशब्दाः एते वर्तन्ते। एतेभ्यः एद्युस् इति प्रत्ययः निपात्यते। यस्मात् प्रत्ययः विहितः तस्य यः अर्थः तत्तद् अर्थसम्बन्धिनः दिनस्य अत्र अर्थबोधः अस्माकं भविष्यति। समीचीनम्। ततः तत्र क्रमशः रूपाणि साधनीयानि, मूले दत्तानि एव। पश्यन्तु, पूर्वस्मिन् अहनि पूर्वेद्युः, पूर्वशब्दात् एद्युस् भविष्यति, सुप्रत्ययः सस्य ऋत्वे विसर्गसति पूर्वेद्युः इति सिद्ध्यति। सकारस्य इति संज्ञा तु न भवति, कुतः? न विभक्तौ तु स्माः, विभक्तिसंज्ञा च प्राग्दिशो विभक्तिः इत्यनेन अस्ति एव। नाम पूर्वस्मिन् अहनि, गतदिनं यद् भवति तद् पूर्वेद्युः इत्युच्यते। पूर्वस्मिन् अहनि यद् भवति तत् पूर्वेद्युः इत्युच्यते। अन्यशब्दः अग्रिमः वर्तते अन्यस्मिन् अहनि अन्येद्युः, अत्रापि अन्यशब्दात् एद्युस् प्रत्ययः, अतः अन्येद्युः इति प्रयोगः सिद्धः भवति। उभयत्रापि यस्य चैत्यनेन अकारस्य तत्र लोपः भवति, यतः अजादिप्रत्ययः परतः अस्ति तद्धितः। समीचीनम्। अग्रे उभयशब्दात् अपि एद्युस् प्रत्ययः भवति, तदेव अग्रे कथयन् अस्ति। उभयोः अह्नोः उभयेद्युः इति कथयन् अस्ति। एवं खलु उभयेद्युः इति रूपं सिद्धं भवति। अतः
इमानि सूत्रगतानि सर्वाणि अपि उदाहरणानि अत्र नैव उभयेद्युः उत्तरविषये अवशिष्टमस्ति। उभयेद्युः इति उक्तं खलु। उत्तरविषये अपि वक्तव्यं खलु। अस्तु, मूले अविशेषान् नोक्तं, सत्यं। तर्हि उत्तरस्मिन् अह्नि इति तत्र अग्रे वक्तव्यम्। एवं खलु। अन्यतरेद्युः सर्वाणि न दत्तानि वा इति भाति। आदौ पूर्वस्मिन् अह्नि पूर्वेद्युः इति दत्तं, सूत्रे पूर्वेद्युः इति अस्ति। तदनन्तरं मूले अन्यस्मिन् अह्नि अन्येद्युः इति दत्तं, मूले अपि तद् वर्तते एव, अन्येद्युः। तदनन्तरं मूले किमस्ति? उभयशब्दं प्रति गतवान् साक्षात् ग्रन्थकारः, परन्तु अन्य उभय इति अन्यशब्दस्य नाम सूत्रं यदि पश्यामः, अन्य उभय इति अनयोः मध्ये अन्येपि शब्दाः वर्तन्ते। अन्य एतस्मात् किं वर्तते? अन्यतरेद्युः इति वर्तते। अतः तत्र अन्यतरशब्दादपि एद्युस् शब्दस्य निपातनं कर्तव्यं। पूर्वदेव भत्वात् अलोपः अन्यतरेद्युः इति रूपं सिद्धं भवति। अग्रे किं वर्तते? अन्यतरेद्यु इतरेद्युः इत्यपि वर्तते। अतः तत्र इतरशब्दात् एद्युस् प्रत्ययः वक्तव्यः। अतः इतरेद्युः इत्यपि रूपं तत्र सिद्धं भवति। अग्रे किं वर्तते? अपरेद्युः। सूत्रं मूलसूत्रं पश्यन्तः भवन्तु। तत्रापि अपर इत्यस्मात् शब्दात् एद्युसि सति अपरेद्युः इति प्रयोगः वक्तव्यः। एवमेव अधरशब्दः अग्रिमः भवति। अधरशब्दादपि अधरस्मिन् अह्नि इति विग्रहे सति एद्युस् प्रत्यये सति अधरेद्युः इति सिद्ध्यति। एवमेव उभयेद्युः, तत्र उभयेद्युः इत्यत्र उभयोः अह्नोः तत्र मूले उक्तवान् खलु। उभयोः अह्नोः उभयेद्युः, तत्र उभयशब्दात् एद्युस् प्रत्ययः भवति, अलोपे सति उभयेद्युः इति च रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र सूत्रगतानां शब्दानां तु सर्वेषामपि नैव उभयशब्दात् उत्तर इत्यपि अस्ति, सत्यम्। अतः उत्तरस्मिन् अह्नि इति विग्रहे सति उत्तरेद्युः इत्यपि उदाहरणं ज्ञेयं, यच्च न मूले उक्तं वर्तते न च व्याख्यायाम् उक्तं वर्तते। व्याख्यायां बहूनि उदाहरणानि नोक्तानि वर्तन्ते। अस्माभिः स्वकीयेन विवेकेन तेषामपि सिद्धिः अत्र ज्ञेया। सामान्यत्वात् मूले तानि उदाहरणानि नोक्तानि, व्याख्यात्रापि तत्र समानमेव कार्यं सर्वत्र वर्तते। अतः पाठकाः स्वयमेव ज्ञास्यन्ति इति कृत्वा अधिकं तत्र नोक्तवान् अस्ति ग्रन्थकारः, व्याख्यातावान्। समीचीनम्। अग्रे वार्तिकम् एकं वर्तते। द्युश्चोभयाद् वक्तव्यः, नाम उभयशब्दात् एद्युस् इति तु अस्ति एव, सत्यं। द्युः प्रत्ययोपि वक्तव्यः। द्युस् इति प्रत्ययोपि वक्तव्यः। कस्मिन् अर्थे? तदेव उभयोः अह्नोः इत्यस्मिन् अर्थे। तर्हि उभयद्युस् सुप्रत्ययः आगच्छति, तस्य हल्यादिना लोपः भवति, सस्य ऋत्वविसर्गे सति उभयद्युः इति रूपं च तत्र सिद्धं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति, अस्मिन् वार्तिके च भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते प्रकारवचने थाल् इत्यस्ति। प्रकारवचने इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। थाल् इति प्रथमान्तं रूपं भवति। प्रकारस्य वचनं प्रकाराय वचनं वा प्रकारवचनं, तस्मिन् प्रकारवचने को नाम प्रकारः इति अचिरेण अस्माकं कृते बोधयिष्यते व्याख्यात्र। समीचीनं। कथयति पञ्चम्यर्थे सप्तमीत्याह, नाम प्रकारवचने इत्यत्र या सप्तमी वर्तते सा पञ्चम्यर्थे वर्तते। अपि च प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकाः तद्धिताः
समर्थानां प्रथमाद्वा एतस्माच्च वा इत्यस्य अनुवर्तनमपि ज्ञेयं। किं सर्वनाम बहुभ्यो ज्यादिभ्यः इति च अधिकारः यः अस्माभिः पूर्वं पठितः तस्य अधिकारस्यापि अत्र उपस्थितिः अवगन्तव्या। समीचीनं। कथयति प्रकारवृत्तिभ्यः इति मूले पश्यन्तु सूत्रार्थं। प्रकारवृत्तिभ्यः किमादिभ्यः थाल् स्यात् स्वार्थे इति। नाम किमादयः किं सर्वं नाम बहुभ्यो द्वयादिभ्यः एते ये वर्तन्ते तेभ्यः प्रकारवृत्तिभ्यः किमादिभ्यः थाल् स्यात्। नाम थाल् प्रत्ययः भवति स्वार्थे स्वकीये एव अर्थे। नाम तेषां शब्दानां यः अर्थः वर्तते तस्मिन्नेव अर्थे स्वार्थे एव तत्र थाल् इति प्रत्ययः भवेत्। एवं खलु। तत्र प्रकारः नाम कः? प्रकारवृत्तिभ्यः इति उक्तं खलु। प्रकारवचने इति सूत्रे यः प्रकार शब्दः उक्तः वर्तते तस्य अर्थः कः तत् कथयति। सामान्यस्य भेदकोऽपि विशेषः प्रकारः इति। सामान्यस्य भेदकः नाम सामान्यः यः वर्तते तस्य भेदकः नाम सामान्यात् पृथक् करोति यः कश्चन विशेषः सः प्रकारः इत्युच्यते। एवं खलु। कथयति यथा बहुभिः प्रकारैः भुङ्क्ते इति विशेषैः गम्यते इति। यथा बहुभिः प्रकारैः भुङ्क्ते। एवं खलु। उपविश्य भुङ्क्ते, उत्थाय भुङ्क्ते, सव्यस्सन् भुङ्क्ते, अपसव्यस्सन् भुङ्क्ते इति बहुभिः प्रकारैः भुङ्क्ते इति विशेषैः गम्यते। एवं खलु। नाम सामान्यस्य भेदकः अत्र विशेषः प्रकारः विवक्षितः वर्तते। सादृश्यम् इत्यपि एकः अर्थः वर्तते प्रकारस्य। सः अर्थः तु अत्र नास्ति। तद्विषये कथयति सादृश्यं त्विह न गृह्यते। नाम अत्र सादृश्यं तु न गृह्यते। भूवादयो धातवः तत्र प्रकारवाचकः एकः स्वीक्रियते, अपरः प्रभृतिवाचकः स्वीक्रियते। तत्र प्रकारवाचकतया वाचकत्वेन तत्र सादृश्यत्वं विवक्षितं भवति, तत्तु अत्र न स्वीक्रियते। सादृश्यं त्विह न गृह्यते। सर्वथा इत्यादौ तदप्रतीतेः नाम सर्वथा इत्यादयः ये थाल् प्रत्ययान्ताः वर्तन्ते शब्दाः तत्र सादृश्यं न भवति खलु। तत्र सादृश्यार्थः नास्ति। प्रत्ययस्तु थाल् अस्ति एव। अतः प्रकृते प्रकारवचने थाल् इत्यत्र सामान्यस्य भेदकः एव ग्राह्यः कश्चन विशेषः प्रकारशब्देन ग्राह्यः। सादृश्यं नास्ति। यथा अर्थात् येन प्रकारेण इति भावः। तदग्रे वक्ष्यते अपि। अग्रे कथयति यथा हरिः तथा हरः इत्यादौ यत्प्रकारवान् हरिः तत्प्रकारवान् हरः इति बोधे सति हरिसदृशः हरः इति फलति। एवं खलु। कः अर्थः? हरिसदृशः हरः इति फलति। कथयति तदभिप्रायेण यथा शब्दस्य सादृश्यार्थकत्वोक्तिः। एवं खलु। तस्य अभिप्रायं पुरस्कृत्य प्रकृते यथा शब्दस्य सादृश्यार्थकत्वेन उक्तिः भवति इति। परन्तु यथा हरि तथा हरः इति यदि कथयामः तर्हि अत्र विद्यमानः यथा अपि च तथा इत्यत्र थाल् प्रत्ययः अस्ति एव खलु। वा न वा?
अत्र थाल् प्रत्ययः अस्ति एव यदि, तर्हि एकत्र तु उच्यमानं वर्तते यत् सादृश्यार्थे अत्र थाल् प्रत्ययः नास्ति। तर्हि यथा हरि तथा हरः इत्यत्र किं सादृश्यार्थः न ग्राह्यो वा? एवं खलु, सादृश्यार्थः नास्ति, अत एव उच्यते खलु तत्र किं यत्प्रकारवान् हरिः तत्प्रकारवान् हि तत्प्रकारवान् हरः, नाम येन प्रकारेण हरिः वर्तते तेन प्रकारेण हरः वर्तते इति कथयति। इति बोधे हरिसदृशः हरः इति फलति। अन्ततः गत्वा सादृश्यार्थः एव खलु जायमानः वर्तते इति व्याख्यातुः अभिप्रायः। अत्र चिन्तनीयम् इतोपि अस्ति। कथयति तदभिप्रायेण यथाशब्दस्य सादृश्यार्थकत्वोक्तिः, नाम यथाशब्दः नाम तादृशम् अर्थं पुरस्कृत्य तत्र सादृश्यार्थः भाति, वस्तुतः साक्षात् सादृश्यार्थः अत्र न स्वीक्रियते। अत्र तु सामान्यस्य भेदकः विशेषः वर्तते इत्येव अत्र प्रतिपाद्यते। कुतः? यतोहि सर्वथा इत्यादिषु सादृश्यस्य अर्थस्य अप्रतीतिः भवति इति। एवं खलु। अतः प्रकारवृत्तिभ्यः नाम तदेव भेदकवृत्तिभ्यः सामान्यस्य भेदकः विशेषः, भेदकोऽपि विशेषः अत्र प्रकारः भवति, नाम विशेषः अत्र प्रकारत्वेन ग्राह्यः इति भावः। एवं किल। अतः यथा इति नाम अर्थगता एषा चर्चा वर्तते, इतोपि अत्र सूक्ष्मतया ज्ञानाय प्रौढग्रन्थोऽपि द्रष्टव्यः स्यात्। तत्त्वबोधिनीकारः किं कथयति? प्रकारवचने यथा सोऽपि तथैव कथयन्नस्ति, सामान्यस्य भेदकः विशेषः प्रकारः, यथा ब्राह्मणसामान्यस्य माठर्काठकादयः इति हरदत्तः। यद्यपि प्रकारे गुणवचनस्य इति सादृश्यं प्रकारः तथापि नेह सादृश्यं गृह्यते अनभिधानात्। अव्यं विभक्ति इति सूत्रे सादृश्यमपि यथाशब्दार्थः इत्युक्तम्। इति केवलस्य थाल् प्रत्ययस्य सादृश्यं नार्थः, किन्तु प्रकारः एव इति इत्युक्तमिति नास्ति पूर्वापरविरोधः इति बोध्यं। तेन प्रकारेण तथा अग्रे कथयति तत्त्वबोधिनीकारः, प्रथमान्तात् तु न भवति सः प्रकारः तथा इति अनभिधानादेव इति भावः। अस्तु, अग्रे भिन्नः विचारः अस्ति। अहं यावदवगच्छन्नस्मि अत्र व्याख्यायां यत् यथा हरि तथा हरः इत्यादौ यत्प्रकारवान् हरिः तत्प्रकारवान् हरः इति बोधे सति हरिसदृशः हरः इति अर्थः पश्चात् तत्र स्वीकृतः भवति, साक्षात् सः अर्थः न स्वीक्रियते। सादृशार्थः अत्र तदेव अग्रे उक्तवान् खलु व्याख्यातापि। तदभिप्रायेण यथा शब्दस्य सादृश्यार्थकत्व उक्तिः, नाम यत्प्रकारवान् हरिः तत्प्रकारवान् हरः इति एतादृश अभिप्रायं पुरस्कृत्य यथा शब्दस्य सादृश्यार्थकत्वम् अत्र प्रतिभाति। वस्तुतः साक्षात् सादृश्यार्थः अत्र नास्ति, अत्र सामान्यस्य भेदकः विशेषः प्रकारशब्देन ग्राह्यः, न तु साक्षात् सादृश्यार्थः ग्राह्यः। अन्यथा सर्वथा इत्यादिषु थालः अनुपपत्तिः जायते, तत्र सादृश्यार्थस्य असम्भवः भवति। एवं खलु। अहं सर्वैः प्रकारैः क्रीडितुं शक्नोमि, एवं खलु। एतद् वक्तुम् अहं सर्वथा क्रीडितुं शक्नोमि, तर्हि तत्र कस्य सादृश्यप्रसङ्गः अस्ति वा? न खलु। एते केचन विशिष्टाः प्रकाराः सन्ति, सामान्यातिरिक्ताः प्रकाराः सन्ति, एभिः प्रकारैः अहं क्रीडनं कर्तुं शक्नोमि। अतः सर्वत्रापि तत्र सङ्गतिः स्यात्। एतदर्थं सामान्यस्य भेदकः अत्र स्वीक्रियते। अधिकः अर्थः नाम यथा हरिः तथा हरः इत्यादिषु सादृश्यार्थः अपि अस्मादेव लभ्यते, परन्तु प्राधान्येन अत्र सामान्यस्य भेदकः विशेषः एव शब्दवाच्यः ग्राह्यः, न तु साक्षात् सादृश्यं सर्वथा इत्यादि प्रयोगसाधनाय इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। इतोपि विस्ताराय तु उदग्रन्थाः अपि सकृद् द्रष्टव्याः स्युः अत्र।
येन प्रकारेण यथा अनेन तेन प्रकारेण तथा इति तु स्पष्टम् अस्त्येव। समीचीनम्। अग्रे सूत्रं वर्तते इदमस्थमुः इति। सूत्रे द्वे पदे स्तः। इदमः इति एकं पदं, थमुः इति च अपरं पदम्। इदमः इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। थमुः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते च अधिकाराः तत्र अनुवर्तन्ते। समर्थानां प्रथमाद् वा एतस्मात् वा इत्यपि अनुवर्तते। सम्यक्। कः अर्थः इति चेत् व्याख्याता कथयति इदं शब्दात् प्रकारवृत्तेः थमुप्रत्ययः स्यात् इत्यर्थः। प्रकारवृत्तेः थमु इति प्रत्ययो भवति, थमुः इति प्रत्ययः भवति। अर्थः स एव यः गतसूत्रे पठितः, परन्तु तत्र इदं शब्दात् थाल् अपि प्राप्यमाणः आसीत्, तस्य थालः बाधः अनेन क्रियते इति भावः। समीचीनम्। अतः इदं तदेव मूले उक्तं थालोपवादः, नाम थालः प्रत्ययस्य अयम् अपवादो भवति इति भावः। कथयति व्याख्याता प्रत्यये उकारः उच्चारणार्थः, नाम प्रत्ययः उकारः वर्तते सः उच्चारणार्थको भवति। कथयति मकारस्य उपदेशे अन्त्यत्वाभावान् नेत्वं, नाम थम् इत्यत्र यः मकारः वर्तते सः अन्ते नास्ति। अन्ते तु उकारः अस्ति अत्र, तस्य एव इति संज्ञा भवति, मकारस्य इति संज्ञा न भवति। केन? उपदेशेन्त्यं हरिः स्यात्। तर्हि तत्र उच्यते अन्त्यः यदि मकारः अस्ति, नाम शङ्क्यते तत्र अन्त्यः यदि मकारः अस्ति तथापि कः क्लेशः? अन्त्यः यदि मकारः अस्ति तर्हि अपि विभक्तिसंज्ञा तु अस्ति एव, न विभक्तौ तु स्माः इत्यनेन तस्य इत्संज्ञायाः निषेधः भविष्यति। सः मकारः तथैव तिष्ठति। सुऔजस् अम् औक्षस् इत्यादिषु अम् इत्यस्मिन् यथा न भवति इति संज्ञा, तद्वत् तत्र स्पष्टीकरणं कुर्वन् कथयन्नस्ति अग्रे व्याख्याता यद्यपि न विभक्तौ तु स्माः इति निषेधादेव मस्य इत्थं न भवति, नाम मकारस्य इति संज्ञा न भवति, तथापि तद् अनित्यत्वज्ञापनार्थं, नाम न विभक्तौ तु स्माः इति नित्यसिद्धान्तः नास्ति, तस्य अनित्यत्वज्ञापनार्थं मकारोच्चारणम् इत्याहुः। नाम प्रकृते मकारस्य उच्चारणम् नाम थमु इत्यत्र मकारस्य उच्चारणं कृतम्। उकारः नाम उकारानुबन्धपूर्वकं मकारोच्चारणं कृतम् इति वक्तव्यं। वस्तुतः एषा पङ्क्तिः इतोपि स्पष्टतां गच्छेत् यदि मकारोच्चारणम् इत्यस्य स्थाने उकारोच्चारणम् इति कथयेत्। परन्तु सङ्गतिः अत्र एवं कर्तव्या, उकारसहितस्य मकारस्य उच्चारणं कृतम् इति। नाम अन्ते मकारः न पठितः, उकारः पठितः। अतः इदम् उकारोच्चारणं ज्ञापयति यत् न विभक्तौ तु स्मः इति अनित्यं वर्तते, नाम सर्वत्र न प्रवर्तते, लक्ष्यानुरोधेन एव प्रवर्तते। किं लक्ष्यम् अपेक्षितं, क्व न विभक्तौ तु स्मः इत्यस्य प्रवृत्तिः नापेक्षिता इति अन्यत्र विस्तरः। अन्यत्र तद् उदाहरणम् अस्माभिः चर्चितम् अस्ति, चर्चयिष्यते वा, चर्चितम् अस्ति कस्मिंश्चित् प्रकरणे। अतः अस्य सम्बन्धः तत्र स्पष्टीकर्तव्यः। यत्र चर्चितं तत्र एकवारम् इदं स्थलमपि अस्माभिः आगत्य दृष्टम् आसीत्। समीचीनम्। अस्तु, अग्रे कथयति इत्थम् इति, नाम मूले उदाहरणं दत्तं खलु इत्थम्। तत्र अग्रे वार्तिकमपि अस्ति खलु, एतदो वाच्यः। मूले पश्यन्तु, मूले एकं वार्तिकं दत्तम् अस्ति। नाम एतद् शब्दस्य स्थाने अपि तत्र इत इति आदेशः वक्तव्यः, थकारादौ प्रत्यये परतः इति अस्य वार्तिकस्य अर्थो भवति।
एवं खलु? नाम एतत् शब्दस्य नैव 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 तथा न। एतदः वाच्य, एतदः इति पञ्चम्यन्तं तत्र वर्तते। नाम एतद् इति शब्दात् अपि थमु प्रत्ययः स्यात्। एतावता इदम् इत्यस्मादेव थमु प्रत्ययः कृतः खलु। एतद् इत्यस्मादपि स्यात् इति भावः। समीचीनम्। अतः तत्र इदम् इत्यस्मात् यदा थमु प्रत्ययः भवति तदा तु इदम् तत्र इदमस्थमो इत्यनेन प्रत्ययः भवति। ततः एते तौ रथोः इत्यनेन सूत्रेण तत्र इदम् इत्यस्य शब्दस्य स्थाने इत् इति आदेशः भवति। इत् थम् इत्थं सुप्रत्ययः तस्य हल्ङ्यानेन तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। इत्थम् इति रूपं सिद्धं भवति। व्याख्याता तदेव कथयति। एते तौ रथोः इति प्रकृतेः इदमः इदादेशः नाम इदमिति या प्रकृतिः वर्तते तस्याः स्थाने इति इति आदेशो भवति इति भावः। अग्रे कथयति एतत् शब्दात् थमु प्रत्यये नाम एतदः वाच्यः इत्यपि उक्तं खलु। एतत् शब्दात् थमु प्रत्यये एतदः इति योगविभागात् इदादेशः नाम एतदः इति योगविभागात् इदादेशः वक्तव्यः इति। नाम एतद् इत्यस्य स्थाने इति इति आदेशः वक्तव्यः। एवं खलु। अतः इत्थम् इत्थं नाम एतत् शब्दात् थमि प्रत्यये परतः अपि तत्र नाम एतद् शब्दस्य स्थाने इदादेशः वक्तव्यः। तत्रापि नाम थमि प्रत्यय एतत् शब्दात् थमि प्रत्यये परतः अपि इत्थम् इत्येव रूपं भवति। परन्तु एतदः इति कस्य योगविभागविषये कथयन्नस्ति एषः व्याख्याता? यतः इदादेशविधायकं सूत्रं किं वर्तते? एते तौ रथोः इत्यनेन खलु इदादेशः उच्यते। इदं शब्दस्य एति इति आदेशौ स्तः इति। सत्यं सत्यम्। एतदोन् इति सूत्रं पठितम् अस्माभिः। तत्र स्मरन्तु, पश्यन्तु गत्वा। योगविभागः कर्तव्यः। एतदः एतेदौ स्तः रथोः तदनन्तरम् अन् इति पृथक् सूत्रं क्रियते। तस्य योगविभागस्य इदं प्रयोजनम् अस्ति। अतः एतदित्यस्य शब्दस्य स्थाने इति आगच्छति। अतः एतत् शब्दात् थमु प्रत्यये परतः अपि इत्थम् इत्येव रूपं भवति इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। प्रकरणस्यास्य अन्तिमं सूत्रम् अधुना वयं पठामः। तच्च सूत्रं भवति एवं किमश्च सूत्रे द्वे पदे स्तः। किमः इति एकं पदं, च इति च अपरं पदं। किमः इत्यत्र पञ्चमी विभक्तिः भवति, एकवचनं च भवति, च इति च अव्ययं भवति। समीचीनं। प्रकारवचने धाल् इत्यस्मात् प्रकारवचनं वचने इति अनुवर्तते। ततश्च प्रकृते इदमस्थमुः इत्यस्मात् थमु इति प्रत्ययः अनुवर्तते। प्रत्ययः परश्च ज्ञाप्रातिपदिकात् प्राग्दिशो विभक्तिः अपि च समर्थानां प्रथमाद् वा एतस्मात् च वा इति अनुवर्तते। सूत्रार्थः ज्ञेयः। कः सूत्रार्थः इति चेत् कथयति व्याख्याता प्रकारवृत्तेः थमुरिति शेषः। नाम प्रकारवृत्तिः यः किं शब्दः तस्मात् थमु इति प्रत्ययो भवति। किं थम् इति स्थितिः जायते। थमु इत्यस्य थम् अवशिष्यते इति वयं जानीमः। कथयति कथमिति नाम किमः कः इति कादेशः। नाम किमः कः इत्यनेन किम् इत्यस्य स्थाने क्षन्तव्यः। किमश्च इत्यनेन थमु प्रत्ययः खलु। सत्यं सत्यं। तर्हि किं थम् किम् इत्यस्य स्थाने किमः कः इत्यनेन क इति आदेशः। कथं कथं सुप्रत्ययः अव्ययादाप्सुपः इत्यनेन तस्य लोपे सति कथम् इति रूपं तत्र सिद्धं भवति। समीचीनम् इत्यस्ति तत्र कश्चन विशेषः अस्मिन् सूत्रे। एवञ्च प्रकरणमिदं सम्पन्नतां गतम्। अन्तिमं सूत्रमपि अत्र पठितम्।
तद्धितेषु प्राग्दिशीयप्रकरणस्य अस्य तत्र चतुर्थः अयं पाठः सम्पन्नताङ्गतः, अन्तिमश्च पाठः सम्पन्नताङ्गतः। सम्पन्नताञ्च गतम् इदं प्रकरणं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रिमपाठे अग्रिमम् अभिनवं प्रकरणमादाय उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।